एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। देशस्य वर्तमानार्थिकावस्थां ज्ञातुं प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्ड ह्यो विभिन्नै विषयगत मन्त्रालय राष्ट्रिय योजना आयोग नेपाल राष्ट्रकोष सहितैः निकायैः सह व्यमृशत्। पश्चात्तन समय अर्थतन्त्रस्य बाह्य सूचकेषु सामान्य सुधारः दृष्टः सन्नपि आन्तर सूचकेषु अपेक्षित सुधारः दृष्टो नास्ति। सर्वकारस्य नीति कार्यक्रमाणाम् आयव्ययकस्य च क्रियान्वयनस्य प्रभावकारितायाः अभावस्य न्यून सञ्चयगत व्यय भवनस्य ऋण प्रवाहे न्यूनतायाः अधिकवृद्धि धनस्य उपभोक्तॄणां याचनायाः न्यूनत्वस्य नैजक्षेत्रस्य क्षीयमाणस्य मनोबलस्य आन्तरोत्पादकत्वस्य वर्धनाभावस्य च समस्यानां सृष्टेः अनन्तरं प्रधानमन्त्री प्रचण्डः सम्बद्ध निकायानां पदाधिकारिभिः सह एवं व्यमृशत्। सर्वकारेण भूकम्प पीडित जनानाम् अस्थाय्यावासानां निर्माणाय प्रथमचरणस्य अब्जैकम् 140 कोटयश्च रूप्यकाणि निष्कासितानि सन्ति। राष्ट्रिय विपद संकट न्यूनीकरण व्यवस्थापन प्राधिकरणस्य अनुसारेण जाजरकोट रुकुम पश्चिम बजाङ बाजुरा सल्यान जनपदानां कृते वित्तमिदं निष्कासितं वर्तते। एतदन्तर्गतं सर्वाधिकं वित्तं जाजरकोट रुकुम पश्चिम जनपदयोः कृते प्रति जनपदं 50 कोटयो रूप्यकाणि निष्कासितानि सन्तीति प्राधिकरणस्य प्रवक्ता ध्रुवबहादुर खड्का अज्ञापयत्। एतस्य अनुसारेण बजाङ जनपदाय 25 कोटयः, बाजुरा जनपदाय 14 कोटयः, सल्यान जनपदाय च 2 रूप्यकाणि च निष्कासितानि सन्ति। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः कथयति देशे चिकित्सा जनशक्तेः उत्पादनस्य वृत्त्युपार्जनस्य च मध्ये अन्तरसम्बन्धो वर्तते। चिकित्सा शिक्षायोगस्य 12उपवेशं पूर्वेद्युः बालवाटार स्थाने सम्बोधयन् प्रधानमन्त्री प्रचण्डः अवदत् चिकित्सा शिक्षा सदृशस्य महत्वपूर्णस्य संवेदनशीलस्य च विषयस्य नियमन व्यवस्थापनयोः कृते संघटितेन आयोगेन निरन्तरं सुधारोन्मुखं कार्यसम्पादनं दिशानिर्देशनं च जायमाने स्तः। प्रधानमन्त्री प्रचण्डः आगामी दिनेष्वपि राष्ट्राय आवश्यक्याः गुणस्तरीय चिकित्सा जनशक्तेः उत्पादने क्रोशशिलायाः प्रमाणीकरणत्वेन आयोगेन कार्याणि सम्पादयिष्यन्ते इति विश्वासम् अभिव्यनक। प्रधानमन्त्री प्रचण्डः चिकित्सा शिक्षाया अध्ययनाध्यापनयोः देशस्य सर्वेषु प्रदेशेषु विस्ताराय आवश्यकीनां सर्वविध जनशक्तीनां विकासेन जनतायाः गृहद्वारेषु गुणस्तरीय स्वास्थ्य सेवाया सरलतया सहजरूपेण च प्रदानात्मकस्य वातावरणस्य सर्जनाय आवश्यकान् विधिगत नीतिगत संस्थागत सुधारान् क्रमेण विधातुं बलं प्रादात्। काष्ठमण्डप जनपद प्रशासन कार्यालयेन पद्मोदय कोणीय भागात् सिंहप्रासादस्य पश्चिमद्वारं सर्वोच्च न्यायालयं माइतीघर मण्डलास्थानस्य चतुर्दिशः क्षेत्राणि माइतीघर स्थलात् बबरमहल स्थानं बिजुली बजार सेतुतः नयाँ बानेश्वर पार्यन्तिकानि स्थलानि च निषिद्ध क्षेत्राणि उद्घुष्टानि वर्तन्ते। कार्यालयेन ह्यो विज्ञप्तिं प्रकाश्य पूर्वेद्युः अस्यैव मासस्य चतुर्थ दिवसात् 30 दिनानां कृते 5 जनेभ्यः अधिकाः व्यक्तयः एकीभूय जनप्रदर्शनं जनयात्रा जनपरिवेष्टनम् अनशनं सभाचेति प्रभृतीनि जनान्दोलनानि विरोधस्य कार्यक्रमान् च आयोजयितुं प्रशासनेन निषेधात्मकः आदेशः क्रियान्वितोऽस्ति। एकस्मात् ततः अधिकेभ्यः वा समूहेभ्यः एकस्मिन्नेव दिने समये स्थाने च एकीभूय अनशनं जनप्रदर्शनं विरोध प्रदर्शनं चेति कार्यक्रमाणाम् आयोजनेन विभिन्न समूहेषु पारस्परिक विवादस्य द्वन्द्वस्य कलहस्य संघर्षस्य च सम्भावनया शान्ति सुरक्षायाः भङ्गापत्तेः कारणेन माइतीघरस्थानात् बानेश्वरस्थानं यावत् निषिद्ध क्षेत्राणि उद्घुष्टानि सन्तीति काष्ठमण्डप प्रमुख जनपदाधिकारी जितेन्द्र बस्नेत ज्ञापयति। आन्दोलनस्य विरोधस्य कार्यक्रमाणाम् आयोजनेन एतत् क्षेत्राणां सार्वजनिक सेवा प्रदायक निकायानां कार्येषु सार्वजनिक सम्पदः संरक्षणे सुरक्षायां च प्रत्यक्षं प्रतिकूल प्रभावः सम्भवति। रुग्णवाहकयानानाम् अग्निशमन वारुण यन्त्राणां सार्वजनिक यातायात साधनानां च सञ्चालनाय अवरोध सर्जनस्य अवस्था च सम्भवति। इत्यतः प्रशासनेन इमानि क्षेत्राणि निषिद्ध क्षेत्राणि उद्घुष्टानि सन्तीति प्रमुख जनपदाधिकारी बस्नेत स्पष्टीकृतवान्।
गणतन्त्र कोरिया देशेन नेपालस्य स्वास्थ्य क्षेत्रस्य क्षमतायाः अभिवृद्धये पूर्णस्वचालिताः जीवरासायनिक स्वास्थ्य परीक्षण सामग्र्यः प्रदत्ताः वर्तन्ते। एताभिः स्वास्थ्य सामग्रीभिः नेपालस्य स्वास्थ्य क्षेत्रे महत्वपूर्णं योगदानं प्राप्स्यतीति अपेक्षितं वर्तते। एताः बहुपयोगिनीः सामग्रीः ह्यः नेपालस्य कृते गणतन्त्र कोरिया देशस्य राजदूतः पार्क थेयङ स्वास्थ्य जनसंख्या मन्त्रालयस्य सचिवस्य डाक्टर रोशन पोखरेलस्य माध्यमेन नेपाल सर्वकाराय हस्तान्तरितवान्। इमाः स्वास्थ्य सामग्र्यः 5 कोटिनां 35 लक्षाणां च रूप्यकाणां वर्तन्ते। टिकटक सामाजिक सञ्जालस्य प्रतिबन्धनात्मकस्य सर्वकारीय निर्णयस्य विरुद्धे सर्वोच्च न्यायालये पञ्जीकारिते आदेशाभियाचन निवेदने ह्यः श्रवणं नाभूत्। न्यायाधीशस्य कुमारचूडालस्य एकल न्यायपीठे एतस्य निवेदनस्य प्रस्तुतौ निर्धारितायां सत्यामपि विलोकनाय समयाभावसूच्यां समावेशनस्य हेतोः श्रवणं नाभवत्। संस्कृति पर्यटन नागरिकोड्डयन मन्त्री सुदन किराँती पारस्परिकास्तित्वस्य स्वीकरणस्य सम्मानस्य च आधारेण नेपाली समाज सञ्चलित स्थिति धारणां व्यनक्ति। नेपाल संवादाग्रे सरतया युनेस्को संघटनेन सहिताभिः 34 संघ संस्थाभिश्च इहो ललितपुरे आयोजितम् एतत् ख्रीष्टवर्षीयं नेपाल संवाद महासम्मेलनं शुभारभमाणः मन्त्री किराँती पारस्परिकास्तित्वस्य स्वीकरणात् अन्येषु प्रभुत्व स्थापनात् स्वतोधिगृह्य न्यायोचित वितरणाभावात् पर्यावरणस्य विनाशात् च द्वन्द्वं सृज्यते इत्यगदत्। असौ सम्प्रति नेपाले सामाजिक सञ्जालः हिंसा विस्तारस्य माध्यमो जात इति भासमाणः सामाजिक सद्भावस्य विशृङ्खलनस्य हेतोः कतिचित् कालाय टिकटक सामाजिक सञ्जाल पिधापितोऽस्तीति अतर्कयत्। रुकुम पश्चिम जनपदे ह्यो दुरापन्नायां पृथक यान दुर्घटनायां 3 जनाः अम्रियन्त। चौरजहारी नगरपालिकायाः 13 वडा क्षेत्रस्य 45 वर्षीयो मस्त बहादुर ओली सानी भेरी ग्रामपालिकायाः 2 वडा क्षेत्रस्य 17 मासानां बालकः प्रतीक बुढा च जीपयान दुर्घटनायाम् अम्रियेताम्। एतत् जनपदस्यैव सानी भेरी ग्रामपालिकायाः 9 वडा क्षेत्रवर्तिनी हासिबाङ स्थानस्य 65 वर्षीया कमला खड्का मगर मोटरसाइकलयानस्य प्रहारेण मृता वर्तते। एवमेव रूपन्देही जनपदे ट्रकयानेन मोटरसाइकलयानं प्रहृतं सत् जनद्वयं मृतं वर्तते। दुर्घटनायां माधव देवकोटा तस्य मोटरसाइकलयानस्य पश्चभागे आरूढा तिलोत्तमा नगरपालिकायाः 2 वडा क्षेत्रवर्तिनो जानकीनगरस्य यादा क्षेत्री च अम्रियतामिति प्रहरी ज्ञापयति। इजरायल देशे हमास नाम्नो विद्रोही समूहेन गत अक्टोबर मासस्य 7 दिवसे आक्रमणं विधाय बन्धकीकृत्य गाजा क्षेत्रं प्रति नीतानां जनानां मध्ये नेपाली विद्यार्थिनः विपिन जोशिनः अवस्था अधुनापि अज्ञाता एव वर्तते। इजरायल देशस्य दक्षिण भागस्थे किबुज अलमिम स्थाने हमास समूहेन आक्रमणं विधाय बन्धकीकृत्य गाजा क्षेत्रं प्रति नीतानां मध्ये जोशी अपि अस्तीति विषय इजरायल देशीय प्रतिरक्षा बलस्य प्रवक्ता अज्ञापयतीति इजरायल देशस्य तेल अभिवर्तिना नेपाली राजदूतावासेन ज्ञापितं वर्तते। इति समाचाराः।